वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इतः पूर्वं सत्रद्वये वर्णानां परिचयः पाणिनिमुनेः यथा सूत्राणि सन्ति तथा तदनुकूलं विवरणं कृतमस्ति। तत्र प्राधान्येन वर्णोच्चारणस्थानानि एवञ्च तत्तत् स्थाने वर्णोच्चारणस्य कृते क्रियमाणः प्रयत्नः कथम् इति विषयः आलोचितः। एवञ्च प्रत्येकं स्थानेभ्यः कति वर्णाः उत्पद्यन्ते इति अपि आलोचितम्। यथा कण्ठस्थानात् अ वर्णः, क ख ग घ ङ इति वर्णः, ह इति वर्णः इति विषये आलोचना कृता। तत्र इतोपि आलोचना कृता अनुस्वारः, अनुस्वारविषये। यतोहि अनुस्वारस्य उच्चारणस्थानं केवलं नासिका इति उक्तमस्ति। तस्मात् अनुस्वारस्य उच्चारणं कथं भवति इत्यपि दृष्टम्। अनुनासिकस्य उच्चारणं कथं भवति इत्यपि अस्माभिः दृष्टं केवलं। किञ्च स्वरानुस्वारयोः स्वर स्वरानुनासिकयोः कः भेदः इति अस्माभिः आलोचितम्। अनुनासिकः इत्यस्य अर्थः एवं, यदा स्वरः उच्चार्यते तदानीमेव तस्य स्वरस्य नासिका सहितम् उच्चारणं क्रियते। यथा आ इति शुद्धम् उच्चारणं, नासिकायाः प्रयोगः नास्ति, परन्तु तत्काले एव आ इति उच्चारण समकालमेव आ इति नासिकायाः अपि अन्तर्भावः यदा भवति तदा इदम् उच्चारणम् अनुनासिकम् अथवा अयम् आ अनुनासिकः आ भवति इति एवम् अस्माभिः दृष्टम्। इत्थं प्रत्येकं स्वराणाम् अनुनासिकस्वरः अननुनासिकस्वरः इति भेदद्वयं भवति। यथा एकः अवर्णः अस्ति चेत् तस्य अनुनासिकः अ इति, अननुनासिकः अथवा निरनुनासिकः अ इति एवं भागद्वयं भवति। तत्र इतोपि एकः विषयः आलोच्यः वर्तते। यथा सर्वेषां स्वराणाम् अनुनासिकत्वम् अननुनासिकत्वम् इति द्वयं सम्भवति, तद्वत् व्यञ्जनेषु सर्वेषां व्यञ्जनानां न भवति, परन्तु य व ल इति त्रयाणाम् एव भवति इति व्याकरणे स्वीकृतमस्ति। य ञ व ल इति एवं रूपेण त्रयाणाम् अनुनासिकत्वम् अनुनासिकत्वं च वर्तते। अन्येषां व्यञ्जनानां तथा नास्ति। तस्मात् स्वराणाम् अनुनासिकभेदाः अथवा प्रकाराः, भेदशब्दस्य प्रकाराः इति अर्थः भवति। अनुनासिकप्रकाराः अननुनासिकप्रकाराः भवन्ति। एवञ्च व्यञ्जनेषु केवलं यवलानां य व ल इति एतेषाम् अनुनासिकभेदाः एवञ्च अननुनासिकभेदाः भवन्ति। तत्र अधुना इतोपि किञ्चित् अग्रे एवं द्रष्टव्यमस्ति यत् व्यञ्जनं यदा उच्चार्यते, स्वरविषये इदं किञ्चिदुक्तं यत् स्वर शब्दोपतापयोः इति धातुः वर्तते। स्वर्यन्ते शब्दन्ते इति स्वराः।
अथवा उदात्तादिभिः स्वयं राजन्ते इति स्वराः इति। स्वराणाम् उच्चारणस्य कृते अन्यस्य कस्यापि वर्णस्य कस्यापि एकस्य स्वरस्य उच्चारणं कर्तव्यं चेत् अन्यस्य कस्यापि वर्णस्य साहाय्यम् अनपेक्षितं भवति, अपेक्षा नास्ति। अ इति उच्चारणीयं चेत् अन्यः अन्यः स्वरः अन्यद् व्यञ्जनं वा अनिवार्यतया आवश्यकं न भवति। परन्तु व्यञ्जनस्य उच्चारणं न केनापि एकाकिनः व्यञ्जनस्य उच्चारणं न केनापि कर्तुं शक्यते। यथा यदि केवलं क इति एव व्यञ्जनं स्वीकुर्मः, तत्र तदर्थं किञ्चित् रचना यदि क्रियते अथवा साहाय्यं किमपि किञ्चित् लेखनार्थं स्थानं स्वीकरोमि तावत् जलम् यथा अ, क इति इत्येव एकं व्यञ्जनम् उच्चारणीयम्। अधुना वर्णलेखनकाले अयमपि अत्र एकः विषयः अवधेयः। सामान्यतः वर्णमाला लेखनकाले सर्वत्र क, ख, ग, घ, ङ इति लिखन्ति। अर्थात् अत्र सर्वत्रापि क इति एकं व्यञ्जनमस्ति, तत्र एकः अवर्णः मिलितः अस्ति। तदा एव कव्यञ्जनेन सह अकारः यदा मिलितः भवति तदा एव क इति चिह्नं लिखितं भवति। इदं चिह्नं अवर्णस्य मेलनेन अयं शुद्धः कवर्णः कव्यञ्जनम् इति वक्तुं न शक्यते। तत्र अ इति वर्णः मिलितः अस्ति, परन्तु शुद्धः कवर्णः कः इति चेत् केवलं कवर्णः लेख्यः चेत् अत्र एवं रूपेण हलन्तचिह्नं यदा हलन्तचिह्नम् इति उच्यते अथवा व्यञ्जनचिह्नं वा उच्यताम्, तद् चिह्नं यदा भवति तदा एव अयं शुद्धः कवर्णः इति बोद्धव्यम्। केवलं व्यञ्जनस्य एवं ईदृशस्य व्यञ्जनस्य उच्चारणं न कर्तुं शक्यते। तदा अर्थात् क- केवलं तत्र स्वरोऽपि न योजनीयः। क इति उक्तं चेत् अ आगतः। क कथं बोद्धव्यं तर्हि क इति किञ्चित् कालम् अग्रे यदि नीयते तर्हि स्वरः श्रूयते, क वर्णः न श्रूयते। यथा यदि कश्चित् वदेत् अहं तु क व्यञ्जनं विनापि स्वरं वक्तुं शक्नोमि, तर्हि अहं तत्र एवं वदामि, किञ्चित् कालं तस्य आकर्षणं कर्तव्यं। यथा इति अहं बहुकालं वक्तुं शक्नोमि, तद्वत् क, परन्तु तत्र क इति उच्चारणं तु आदौ एव अल्पकालं भवति, ततः परन्तु अ इत्येव ध्वनिः अग्रे श्रूयते। अथवा की, अत्र प्रथमं क इति अस्य उच्चारणमस्ति, अनन्तरं तु इकारस्य एव वर्तते। तत्र ककारस्य उच्चारणं बहुकालं न भवति। अ, तस्मात् क इति व्यञ्जनस्य अथवा कस्यापि व्यञ्जनस्य उच्चारणं स्वातन्त्र्येण न भवति। कस्यापि स्वरस्य आवश्यकता भवति। तत्र द्वेधा व्यवस्था सम्भवति। स्वरात् स्वरात् परं किमपि योजनीयम् अथवा स्वरात् पूर्वं किमपि योजनीयम् एवं। तर्हि क अ इति अनयोः मेलनेन क इति भवेत्, अथवा अ इति पूर्वं यदि स्वरः दीयते तर्हि अक् इति भवति, अक्। तर्हि परन्तु तदा अक इति उच्चारणं न सम्भवति, अक् इति। अर्थात् स्वरः पूर्वं योजनीयः परं वा योजनीयः इति द्वेधा गतिः भवति। तस्मात् क
यदि परम योज्यते तर्हि क इति भवति, यदि पूर्वं योज्यते तर्हि अक् इति भवति। तत्र अक् इति अहं कर्तुं शक्नोमि। क इति आकर्षणं करोमि, बहुकालम् उच्चारणं करोमि चेत् अ इत्यस्यैव उच्चारणं भवति। क इत्यस्य उच्चारणं न केनापि अधिककालं कर्तुं शक्यते। तत्र पुरुषप्रयत्नेन क वर्णस्य अत्यल्पम् उच्चारणम् अथवा अत्यधिकम् उच्चारणम् इति नैव सम्भवति। तस्मात् व्यञ्जनस्य उच्चारणं तदर्थम् अत्र किं किम् आयातम् इति चेत् केवलं व्यञ्जनस्य उच्चारणं स्वरस्य साहाय्येन भवति, परन्तु तत्र व्यञ्जनस्य उच्चारणार्थं किञ्चित् कालः आवश्यकः भवति। स च कालः पुरुषनिर्भरः नास्ति। अर्थात् अहं स्वयं अल्पकालेन उच्चारणम् अथवा अधिककालेन कवर्णस्य उच्चारणम् इति कर्तुं न शक्नोमि। स्वरविषये किञ्चित् कर्तुं शक्नोमि, व्यञ्जनविषये न शक्नोमि। तर्हि अयं यः कवर्णस्य उच्चारणकालः, सः तस्य कालस्य मात्रा अथवा परिमाणं कियदिति चेत् अर्धमात्रा इति वक्तव्यम्। अर्धमात्रा अस्ति। तस्मात् क इति व्यञ्जनम् अथवा व्यञ्जनस्य उच्चारणकालः अर्धमात्रिकः इति वक्तुं शक्यते। अर्धमात्रिकः। तर्हि अयं यः अर्धमात्रिकः कालः वर्तते, ततः द्विगुणः यदि कालः क्रियते तर्हि सः एकमात्रा भवेत्। एकमात्रा। एकमात्रायाः अपि द्विगुणः कालः क्रियते चेत् द्विमात्रा। एवञ्च एकमात्रस्य त्रिगुणं कृतं चेत् त्रिमात्रा इति। एवम् एकमात्रा, द्विमात्रा, त्रिमात्रा। अथवा यस्य यस्य उच्चारणस्य कृते एकमात्रा कालः आवश्यकः, स वर्णः एकमात्रिकः इति शब्दप्रयोगः कर्तुं शक्यते। यस्य उच्चारणस्य कृते एका मात्रा कालः, एकमात्रा परिमाणं कालः आवश्यकः भवति, सः वर्णः एकमात्रिकः। यस्य उच्चारणस्य कृते एवं एकमात्रा काल आवश्यकः, अर्थात् यः वर्णः एकमात्रिकः, सः ह्रस्वः इति उच्यते। यस्य उच्चारणस्य कृते मात्रा द्वयम् अपेक्षितं, सः द्विमात्रिकः इति वक्तुं शक्यते। द्विमात्रिकः वर्णः भवति, सः दीर्घः इति उच्यते। दीर्घः। एवञ्च यस्य वर्णस्य कृते मात्रा त्रयं ये कालः आवश्यकः भवति, सः भवति त्रिमात्रिकः। त्रिमात्रिकः यः भवति, तस्य नाम भवति प्लुतः। एवञ्च व्यञ्जनम् अर्धमात्रिकम् एव भवति। व्यञ्जनं कदापि एकमात्रिकं, द्विमात्रिकं, त्रिमात्रिकं वा न भवति। व्यञ्जनं ह्रस्वं, दीर्घं, प्लुतं वा न भवति। कुतः इति चेत् व्यञ्जनस्य उच्चारणस्य कृते पुरुषप्रयत्नेन अधिककालम् उच्चारणम्, अल्पकालं वा उच्चारणं कदापि न सम्भवति। तत् तावदेव भवति। तत्तु प्रदर्शितमपि। क इति उच्चारणे अथवा अक् इति उच्चारणे क इति व्यञ्जनस्य कृते तावानेव कालः दातुं शक्यः, न न्यूनः न अधिकः। तस्मात् तत् अर्धमात्रिकम् उच्चारणं तस्य वर्तते। तस्मात् व्यञ्जनम् अर्धमात्रिकं भवति। स्वराः ह्रस्वाः, दीर्घाः, प्लुताः भवन्ति। व्यञ्जनानि कदापि न ह्रस्वाः, न दीर्घाः, न प्लुताः। स्वराः ह्रस्वाः भवन्ति, दीर्घाः भवन्ति, प्लुताः भवन्ति। स्वराणां विषये अर्धमात्रिकम् उच्चारणं न भवति इत्यपि अत्र अवधेयम् अस्ति। तस्मात् ह्रस्वदीर्घप्लुताः इति संज्ञात्रयं केवलं स्वराणाम् एव, अचाम् एव। अच् इति प्रत्याहारः किल, अच्। तर्हि अच् एव ह्रस्वः भवति, दीर्घः भवति, प्लुतः भवति। तत्र कः ह्रस्वः, कस्य ह्रस्वदीर्घप्लुतः भेदाः भवन्ति इति अग्रे विस्तारः कर्तव्यः अस्ति। परन्तु अत्र एवं रूपेण ह्रस्वदीर्घप्लुतभेदः भवति। तत्र पाणिनिमुनिना तदर्थं सूत्रमपि प्रणीतम् अस्ति। परन्तु सूत्रशः आलोचनं किञ्चित् परं कुर्मः, तत्र चिन्ता नास्ति। तर्हि एकः स्वरः गृहीतः चेत्, यथा
इति स्वरः गृहीतः चेत् इति मूलस्वरः इति वयम् अत्र वदामः। एकः इत्येव स्वरः अस्ति, तस्य आ इति भेदत्रयम्। ह्रस्वः दीर्घः प्लुतः। प्रथमः अकारः ह्रस्वः, द्वितीयः दीर्घः वर्तते, एवञ्च तृतीयः प्लुतः वर्तते। कथम् उच्चारणम् एतेषां तर्हि? अ आ ओ इति प्रथमस्य कृते एकमात्रिकः कालः, द्वितीयस्य कृते मात्राद्वयं, तृतीयस्य कृते मात्रात्रयं कालः देयः भवति। तर्हि अत्र एवं वक्तुं शक्यते अथवा उच्यते यत् इत्यस्य ह्रस्वदीर्घप्लुतभेदेन भेदत्रयम्। अ आ ह्रस्वः अकारः, दीर्घः आकारः, प्लुतः इति वर्णः इति एकस्यैव अकारस्य भेदत्रयम्। तत्रापि पुनः यथा अस्माभिः किञ्चिदालोचितं यत् यथा आ भवति, तस्य अनुनासिकत्वम् अपि कश्चित् पक्षः अस्ति। आ इति तर्हि सर्वेषां स्वराणाम् एवम् अस्ति। यथा ह्रस्वः अकारः वर्तते, अस्माकं या आलोचना अत्र समारब्धा वर्तते, तत्र यः ह्रस्वः भवति तस्य शब्दान् अपसार्य अधः लिखामि। तर्हि यः वर्तते तस्य इत्यपि कश्चित् भेदः अस्ति। इत्यस्यापि इति भेदः वर्तते। एवञ्च प्लुतविषयेपि तथैव अ एवञ्च एवं। तर्हि अधुना इति वर्णः ह्रस्वदीर्घप्लुतभेदेन त्रेधा अ इति, एवञ्च एकः अपि अ इति तस्य भेदः आ प्लुतस्य अ इति। तर्हि षड् भेदाः उपलभ्यन्ते इत्येवं रूपेण एकस्य वर्णस्य एवं षड् भेदाः एतावता अस्माकं पुरस्तात् आगताः। अधुना अ, अस्माकं यथा कण्ठः इति उच्चारणस्थानम् अस्ति किल, कण्ठः इति उच्चारणस्थानं, तत् स्थाने तत् यथा वायुनलिका भवति, एवम् अत्र नलिका प्रदर्शनार्थं यथा इयं नलिका वर्तते एवं चिन्तयामः। तर्हि एतावती दीर्घा नलिका वर्तते। नलिकायाः वायुनलिकायाः भागद्वयं कल्पनीयम्। अधस्तनः भागः, उपरितनः भागः इति भागद्वयम्। अर्थात् अत्र कण्ठे कंठस्थानीया या वायुनलिका, तस्याः भागद्वयं कल्पनीयम्। अधस्तनः भागः अथवा नीचैः भागः, उच्चैः भागः, ऊर्ध्वभागः। अत्र उच्चैः भागः इत्यस्य अर्थः उपरितनभागः। यथा मम एतावान् हस्तः वर्तते, तस्य यदि भागद्वयं करोमि, तर्हि यः अधोभागः वर्तते, एतावान् भागः वर्तते, सः नीचैः भागः। अयं भागः ऊर्ध्वभागः अथवा उच्चैः भागः। उच्चैः, केवलम् उच्चैः इत्येव शब्दः पर्याप्तः भवति। नीचैः इत्येव शब्दः पर्याप्तः भवति। अयम् उच्चैः, अयं नीचैः इति। तर्हि एवं कण्ठस्य यदि भागद्वयं कुर्मः, एतावान् कण्ठः वर्तते, भागद्वयं कृतम् उच्चैः नीचैः। अ, अ, उच्चैः अथवा ऊर्ध्वभागः वर्तते, तत्र अत्र सामान्यतः वर्णोच्चारणकाले वयं किं कुर्मः, यत् जिह्वायाः अग्रम् उपाग्रं मध्यं मूलं वा गृहीत्वा तत् तत् स अंशः मुखे तत्तत् सम्बद्धस्थानेन स्पर्शं करोति। वायुनलिकायाः आकुञ्चनं करोति, कदाचित् सम्पूर्णतः अवरोधं करोति इति विषये अस्माभिः किञ्चित् आलोचितं। तर्हि यथा कण्ठः इति एकं स्थानं,
तत्र जिह्वायाः प्रायः मूलमस्ति। तर्हि तत् जिह्वामूलं अ, तत् कण्ठेन सह स्पर्शं करोति अथवा संपर्कं करोति, किंचित् आकुञ्चनं करोति। यदा कण्ठस्य अस्माभिः भागद्वयं कृतं, कण्ठस्य उपरितनभागेन सह तत् आकुञ्चनं वा वायुनलिका रोधं वा करोति, तदा ततः तथाविधस्थितौ यः वर्णः उच्चारितः भवेत् सः स्वरितः इति उच्यते। स्वर एवं केवलं स्वराणां विषये एव संभवति, व्यञ्जनानां विषये स्वरितः उदात्तः अनुदात्तः वा इति न संभवति। एवञ्च स्वरितः इति न, अयम् उदात्तः इति उच्यते। उच्चैः यत् स्थानं तत्र जिह्वायाः तत्तत् अंशः यदा संबंधं करोति, आकुंचनं करोति, किंचित विवरं करोति अथवा संपूर्णं अवरोधं करोति, यत्वा स्वराणां विषये तु संपूर्णः अवरोधः आवश्यकः न भवति, ईषद् आकुंचनं करोति तावदेव। तर्हि तद् यत् आकुंचनं वर्तते तद् कण्ठस्य उपरितनभागेन सह यदि कृतं, ततः यदि स्वरः निष्पन्नः उत्पादितः, तर्हि स स्वरः उदात्तः इति उच्यते। तत्र सूत्रमपि अस्ति, उच्चैः उदात्तः। वस्तुतः अत्र उच्चैः उदात्तः, उच्चैरुदात्तः इति सूत्रमस्ति। मूले तु उच्चैरुदात्तः इति सूत्रम्। उच्चैः उच्चैरुदात्तः। तर्हि उच्चैः उदात्तः, उच्चैः इत्यस्य अर्थः कः आगतः इति चेत् कंठे उपरितन भागः, कंठस्य भागद्वयं कल्पनीयं, तत्र यः उपरितन भागः भवति सः अत्र उच्चैः शब्देन बोद्धव्यः। सामान्यतः उच्चैः इत्यनेन केचित् चिन्तयन्ति तत् यथा वचन काले, शब्द निर्माण काले महान शब्दः इति सामान्यतः केचित् चिन्तयन्ति, महान शब्दः। परन्तु महान शब्दः इति अर्थः न कर्तव्यः। महान शब्दः इति अर्थः नास्ति। किं तर्हि अस्ति, उपरितन भागस्य व्यवहारं कृत्वा कंठस्य भागद्वयं कल्पनीयं, तत्र उपरितन भागं गृहीत्वा केवलम् उच्चारणं कर्तव्यं। शब्दः महान् शब्दः यथा इति शब्दः अधिकः अपि कर्तुं शक्यते, परन्तु तथा महान् शब्दः अत्र अभिप्रेतः नास्ति। तर्हि उपरितनभागात् निष्पादनम् अपेक्षितम् अस्ति। तद् वाल्यूम् यत् उच्यते किल आङ्ग्लभाषायां, वाल्यूम्, महान् शब्दः इति वाल्यूम् अधिकं तदा उदात्तः, वाल्यूम् न्यूनं लघु शब्दः तदा अनुदात्तः इति नास्ति। वाल्यूम् समानमेव भवतु, परन्तु केवलम् उच्चारणकाले ऊर्ध्वभागं व्यवहृत्य उच्चारणं कर्तव्यम्, अधोभागं व्यवहृत्य उच्चारणं कृतं चेत् अनुदात्तः भवति। तत्र सूत्रमस्ति, नीचैरनुदात्तः, नीचैः अनुदात्तः। तर्हि उच्चैः इत्यस्य अर्थः ओ, ओ, कण् कण् ताल्वादीनाम् अथवा कण्ठादीनां भागद्वयं कल्पनीयं, तत्र भागं व्यवहृत्य वर्णः निष्पाद्यते चेत् सः उदात्तः। अधस्तनभागः नीचैः यत् स्थानं तद् व्यवहृत्य यदि वर्णः उत्पादितः, तर्हि सः अनुदात्तः इति अत्र बोद्धव्यम्। उच्चैरुदात्तः नीचैरनुदात्तः इति एवं रूपेण उक्तमस्ति। तत् उच्चारणं कथं स्यात् तर्हि, अ इति वर्णः वर्तते, अ, तस्य यदि उच्चारणं कुर्मः तर्हि उपरितनभागे यदि कुर्मः अ अ इति भवति। अधः यदि कुर्मः अ अ, तर्हि अ अ अ वॉल्यूम् अधिकं नास्ति क्वापि, ध्वनिः महान् न भवति, ध्वनिः समानः एव भवति, तथापि भेदः उच्चारणे अस्ति। अ अ इति एवं रूपेण पार्थक्यं भवति।
एवं सर्वेषां स्वराणाम् उदात्तः भवति अनुदात्तः भवति इति एवं रूपेण भेदाः सन्ति। तत्र यथा उदात्तादिभेदाः सन्ति तद्वत् कस्यापि वर्णस्य उच्चारणं कर्तव्यं चेत् ये वयम् एवमपि कर्तुं शक्नुमः अथवा क्रियते। अ, यथा वायुनलिका वर्तते, वायुनलिकायाः भागद्वयं कृतं, ऊर्ध्वभागं व्यवहृत्य तत्र तस्य आकुञ्चनादिकं कृत्वा वर्णः उच्चारितः चेत् सः स्वरः उदात्तः इति उच्यते। अधोभागं व्यवहृत्य कृतः चेत् सः अनुदात्तः उच्यते। अधुना एककालम् ऊर्ध्वभागस्यापि व्यवहारः अधोभागस्यापि व्यवहारः कृतः चेत् यः वर्णः निष्पन्नो भवति सः स्वरितः इति उच्यते। किं कर्तव्यमस्ति? यथा के उपरितनभागस्यैव व्यवहारं कुर्मः चेत् अ इति उच्चारणं भवति। अधोभागः न व्यवहृतः। केवलम् अधोभागः व्यवहृतः चेत् अ इति उच्चारणं भवति। अधुना द्वयोः एककालम् एकस्य वर्णस्य कर्तव्यम्। प्रथमम् उदात्तः ततः परम् अनुदात्तः इति यत् तयोः क्रमेण एवं रूपेण योजना कर्तव्या, मेलनं कर्तव्यम्। उदात्तस्य कृते यत् स्थानं तत् स्थानम्, अनुदात्तस्य कृते यत् स्थानम्, अधोभागः, द्वयोः व्यवहारः कथम् इति चेत् अ अ इति रूपेण द्वयोः व्यवहारः। अर्धभागः कालस्य अर्धभागः उपरितनभागे, कालस्य अवशिष्टः अंशः अधस्तनभागे व्ययीकर्तव्यः। तदा यद् उच्चारणं भवति तद्भवति स्वरित। तदा यः स्वरः उच्चारितो भवति सः स्वरितः। तस्मात् यदि कश्चित् स्वरः उदात्तः अस्ति तर्हि तस्मिन् उदात्तत्वम् अस्ति अथवा तस्य धर्मः उदात्तत्वम्। कश्चित् स्वरः अनुदात्तः अस्ति चेत् तस्य धर्मः अनुदात्तत्वम्। कश्चित् ह्रस्वः अस्ति चेत् तस्य धर्मः ह्रस्वत्वम् इति। वयं यथा सुन्दरः रामः अस्ति चेत् रामस्य सुन्दरत्वम् इति धर्मः। तद्वदत्र उदात्तस्य धर्मः उदात्तत्वम्, अनुदात्तस्य धर्मः अनुदात्तत्वम् इति। उदात्तत्वम् अनुदात्तत्वम् इति द्वौ वर्णधर्मौ। एवं द्वौ वर्णधर्मौ यदि एकस्मिन् स्वरे गृह्येते, समार्हीयेते, समाहारः इति एकत्र आनयनम्। उदात्तत्वम् अनुदात्तत्वम् इति द्वौ वर्णधर्मौ समार्हीयेते यस्मिन् एकस्मिन् स्वरे अचि, सः अच् अथवा सः स्वरः स्वरितः इति उच्यते। तस्मात् तत्र सूत्रमपि गतं, समाहारः स्वरितः। समाहारः इत्यस्य अर्थः उदात्तत्वस्य अनुदात्तत्वस्य च एकत्र एकस्मिन् स्वरे आनयनम्। इदम् आनयनम् एव समाहारः। एवं कृतं चेत् यः यः स्वरः उच्चार्यते तस्य नाम स्वरितः इति कर्तव्यं। तर्हि उदात्तः, अनुदात्तः, स्वरितः इति त्रयः भेदाः भवन्ति। एवं रूपेण प्रत्येकं स्वराणाम् एवं रूपेण भेदत्रयं भवति। तर्हि अस्माभिः यदा भेदालोचना कृता तत्र एकस्य स्वरस्य ह्रस्वदीर्घप्लुतभेदेन त्रयः भेदाः। तत्र पुनः उदात्तत्वानुदात्त किं तत् अनुनासिक एकैकस्य पुनः भेदद्वयम्। एवञ्च यदि एकस्य एकस्य अकारस्य यथा स्वरितः उदात्तः अनुदात्तः स्वरितः इति भेदः भवति तर्हि तस्य टङ्कनं कथं कर्तव्यम् इति चिन्ता जायते। किञ्चित् पश्यामि तावत् सम्भवति न वा। कथं तत् चिह्नं कथं देयम् इति मम अत्र विचारः। यथा एकः तस्य अधः चिह्नं तत्र कथञ्चित् एवं कर्तुं शक्नुमः। अंडरलाइन इति यदुच्यते अधोरेखा, सा दत्ता चेत्
भवेत् परन्तु। एवम् अधोरेखा दत्ता। तर्हि अयम् इदं चिह्नम् अनुदात्तस्य कृते, उदात्तस्य कृते चिह्नं न भवति। परन्तु चिह्नं नास्ति चेत् उदात्तः एव इति नियमः नास्ति, परन्तु उदात्तस्य चिह्नं नास्ति। स्वरितस्य कृते उपरि एका रेखा देया भवति। उपरि रेखादानं सम्भवति वा किञ्चित् पश्यामि तावत्। न भवति, क्लिष्टमस्ति। कापि व्यवस्था अत्र नास्ति मन्ये। किञ्चित् अवलोकनीयं भवति। न लभ्यते, भवतु वयम् अत्र इदम् एकं चिह्नं दद्मः। वस्तुतः उपरि एका रेखा देया भवति। चिह्न यत् स्वरचिह्नं वर्तते, अयम् अ इति वर्णः अस्ति, तस्य उपरि अ, एवं अ, रेखा दीयते, तर्हि स्वरितस्य चिह्नं भवति। एवं रूपेण त्रयः भेदाः एकस्य अकारस्य। तद्वत् यथा अ इति अननुनासिकस्य त्रयः भेदाः, तद्वत् अनुनासिकस्यापि त्रयः भेदाः भवेयुः। अत्र अननुनासिकचिह्नं दत्तं चेत् त्रयः भेदाः। तर्हि एवं रूपेण एकः एव ह्रस्वः अकारः उदात्तः अनुदात्तः स्वरितः अथवा अनुदात्तः उदात्तः स्वरितः इति भेदेन त्रिविधः। एवञ्च अननुनासिकस्य भेदत्रयम्, अननुनासिकस्य भेदत्रयम्। तर्हि एकः ह्रस्वः एव षड्विधः अधुना लब्धः। एकः ह्रस्वः षड्विधः, तद्वत् दीर्घोऽपि षड्विधः भवेत्। एवमेव दीर्घस्यापि आयोजनं कर्तुं शक्यते। किं तत्र कर्तव्यं? प्रथमः तत्र अधोरेखादेया, उदात्तस्य कृते चिह्नं नास्ति। एवञ्च इदम् इदं यत् चिह्नं मया दत्तमस्ति तत् स्वरचिह्नं नास्ति, परन्तु अधुना अत्र टङ्कनार्थं व्यवस्थां न प्राप्नोमि, तस्मात् तथा करोमि इति किञ्चित् अवधेयम्। अन्यथा तत्र भ्रमः भवेत्। तर्हि एकः अह्रस्वः यः भवति, सः षड्विधः, तस्य षट् प्रकाराः, अथवा सः षड्विधः भवति। एकः दीर्घः गृहीतः चेत् सोऽपि, तस्यापि षट् प्रकाराः सन्ति। एवमेव प्लुतस्यापि षट् प्रकाराः भवेयुः। तर्हि आहत्य किं स्यात् इति चेत्, ह्रस्वस्य षड्भेदाः, दीर्घस्य षड्भेदाः, प्लुतस्य च षड्भेदाः। तर्हि इति एवं रूपेण एकः अवर्णः, तस्य कति भेदाः भवेयुः इति चेत् अष्टादश भेदाः भवेयुः। ह्रस्वस्य षड्भेदाः, दीर्घस्य षड्भेदाः, प्लुतस्य च षड्भेदाः अथवा षट् प्रकाराः। तर्हि इति एवं रूपेण अत्र इदम् अस्माभिः ज्ञातुं शक्यते। एकः अकारः षड्विधः भवति। एवं यथा अवर्णस्य एकस्य अकारस्य अष्टौ भेदाः, क्षम्यताम्, अष्टादश भेदाः, तद्वत् एकस्य ई वर्णस्य अष्टादश भेदाः, उ वर्णस्य अष्टादश भेदाः भवन्ति, ऋ वर्णस्य अपि अष्टादश भेदाः भवन्ति। या यः लृ वर्णः भवति तस्य द्वादश एव भेदाः भवन्ति। कुतः इति चेत् तस्य दीर्घः नास्ति। लृ वर्णस्य दीर्घः नास्ति, तस्मात् तस्य द्वादश भेदाः। एवम् ए इत्यस्य द्वादश भेदाः सन्ति। कुतः इति चेत् ह्रस्वः नास्ति, एकारस्य ह्रस्वः नास्ति। एवं यः ओकारः भवति तस्य द्वादश भेदः, अस्यापि ह्रस्वः नास्ति। ऐ इत्यस्यापि द्वादश भेदः, तस्यापि ह्रस्वः नास्ति। औ इत्यस्यापि द्वादश एव भेदाः, ह्रस्वः नास्ति। तर्हि एतेषां ह्रस्वः नास्ति इति वयं साधारणरूपेण वक्तुं शक्नुमः। ए ओ ऐ औ एतेषां ह्रस्वाभावः, ह्रस्वः नास्ति। ह्रस्वाभावात् द्वादश भेदाः। लृ वर्णस्य दीर्घः नास्ति, दीर्घाभावात् द्वादश भेदाः। ई अ ई उ ऋ एतेषां प्रत्येकम् अष्टादश भेदाः।
भवन्ति इति एवं रूपेण आहत्य स्वराणाम् एतावन्तः स्वराः सन्ति वस्तुतः कति इति चेत् अष्टादश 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 पुनः योगः कर्तव्यः चेत् द्वादश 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 पञ्चवारं द्वादश इति भवेत् तर्हि यः योगः भवेत् अशीतिः द्विनवतिः अथवा हा एवं 92 इति यदुच्यते प्रायः इति एवं योगः अत्र नैव त्रिंशत् द्वात्रिंशदुत्तरशतम् इति योगः वा एवं खलु अष्टादश अष्टादश वारचतुष्टयम् द्वादश वारपञ्चकम् च योगः एव अस्ति एवं रूपेण अत्र द्वात्रिंशदुत्तरशतं केवलं स्वराः सन्ति संस्कृते कति वर्णाः इति यदा प्रश्नः क्रियते तदा प्रश्नकर्ता पुनः प्रष्टव्यः भवन्मते अत्र अवर्णस्य कति भेदः ग्राह्यः तदादौ निर्णीयतां तदा वयं वदामः संस्कृते कति वर्णाः सन्ति केवलम् एवं रूपेण विस्तारः क्रियते चेत् द्वात्रिंशदुत्तरशतं स्वराः एव सन्ति व्यञ्जनानां ह्रस्वदीर्घप्लुतभेदाः न भवन्ति उदात्तानुदात्तस्वरिताः इति भेदाः अपि न भवन्ति अनुनासिकनिरनुनासिकभेदस्तु केवलं यवलानाम् अस्ति तर्हि गणना कर्तव्या चेत् इति एवं रूपेण सर्वेषां गणना कर्तव्या भवति इति अत्र किञ्चित् अवधेयम् अस्ति इति स्थितिः तर्हि अत्र अस्माकं अद्य यः पाठः जातः तत्र ह्रस्वदीर्घप्लुतभेदाः के एवञ्च उदात्तः अनुदात्तः स्वरितः इत्यपि अनेन किं बोद्धव्यम् इति तत्र स्वरितस्य विषये इदं बोद्धव्यं भवति स्वरिते प्रथमार्धभागः उदात्तः भवति उत्तरार्धभागः अनुदात्तः भवति तत्रापि एवमस्ति यत् अधुना क्वचित् स्वरितस्वरः आगतः क्वचित् स्वरितस्वरः अर्थात् पूर्वम् उदात्तभागः अनन्तरं अनुदात्तभागः एकस्मिन्नेव स्वरे इति एवम् आगतं तदा यदि ईदृशात् स्वरितात् परं एकः स्वरितः स्वरः आगतः ततः परम् उदात्तः आगतः अथवा स्वरितः आगतः उदात्तो वा भवतु स्वरितो वा भवतु तदा अयं यः अनुदात्तः वर्तते तस्य यः द्वितीयार्धभागः अनुदात्तभागः तस्य उच्चारणम् अनुदात्तम् एव भवति परन्तु स्वरितात् परं यदि अनुदात्तः आयाति प्रचयः वा आयाति तदानीं तत् स्वरितस्य अनुदात्तभागस्य उच्चारणम् अनुदात्ततरं भवति अनुदात्ततरं भवति कथम् इति चेत् अग्निमीळे पुरोहितम् इत्यत्र तत् अधुना वस्तुतः कालः अत्यल्पः वर्तते तस्मात् तस्य विस्तरं न करिष्यामः परन्तु इदम् अत्र बोद्धव्यं यत् उदात्तात् स्वरितात् परम् उदात्तः स्वरितो वा अस्ति चेत् स्वरितस्य अनुदात्तभागस्य उच्चारणम् अनुदात्तमेव तिष्ठति स्वरितात् परम् अनुदात्तः प्रचयः वः आयाति चेत् तत् अनुदात्तभागस्य उच्चारणम् उदात्ततरं भवति तत् कथम् इति चेत् अग्रिमपाठे वयम् आलोचयिष्यामः एतावता अलम् ओम्